नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो धुराधर्षः कृतज्ञः कृतिरात्मवान् इति 22तमः श्लोकः। एतावत्पर्यन्तं तत्र गतदिने बहु सम्यक् रूपेण चर्चा जाता इति अहं न चिन्तयामि। अत्र गतचर्चायां पिछले चर्चा में हिरण्यगर्भः इति विषये चर्चितं, भूगर्भः इति विषये माधवः, मधुसूदनः, इन सारे विषयों में चर्चा किए थे। तत्र इतोपि सम्यक् रूपेण चर्चा कर्तुं शक्यते सज्जनसङ्गैः अथवा ये येषां चित्त सम्यक् जातमस्ति तेषां सङ्गेन क्रमशः तस्य अर्थं सम्यक्तया स्फुरति। अधुना हिरण्यगर्भः इति विषये किमासीत्? हिरण्यम् इत्युक्ते सुवर्णं, सुवर्णं गर्भे सुवर्णगर्भः इत्युक्ते सर्वेषां सुवर्णमय गर्भः, सभी का जो गर्भ है अन्तः यदस्ति सुवर्णमयः इति, तस्य सुवर्णवर्णस्य वर्णः भवति, सुवर्णवर्णकः वर्णः होता है इत्युक्ते कथं नेत्रेषु यद् दृश्यते तदस्ति वा इत्युक्ते प्रकाशः इत्येवम् अर्थः। यथा सूर्यः इति पूर्वम् आगतं, सूर्यः कथम् अस्ति? सुवर्णगर्भः, हिरण्यगर्भः इत्येव दृश्यते खलु। तथैव सर्वं ज्ञानमपि कथं, कुतः आगच्छति? सभी ज्ञान किस प्रकाश से आता है? सर्वेषां ज्ञानानां मूलं यः गर्भः अस्ति, गर्भप्रकाशः, सः एषः एव अस्ति, यही है। अ, तत्र हिरण्य इति एव, हिरण्यं नाम सात्विकम् इत्यपि अस्ति। यथा सात्विकम् इत्युक्ते विद्यमानं, जो है वही सात्विक होता है। तर्हि हिरण्यवर्णः सात्विक वर्णमपि उच्यते, सात्विक भी कहा जाता है। हिरण्यम् इत्युक्ते श्वेतः अपि भवति, शुद्धः इत्यपि भवति, शुद्धवर्णः। पुनः प्रकाशः इत्यपि अर्थः भवति। तर्हि सर्वेषां प्रकाशः यः अस्ति हिरण्यगर्भः इति। पुनः वेदान्तसारे सर्वेषां सूक्ष्मशरीराणां समष्टिः इति। सारे सूक्ष्म शरीरों को एक कहते हैं तो उसको हिरण्यगर्भ कह सकते हैं। यथा सर्वेपि सूक्ष्म शरीराणि एकम् इति वस्तु, एकमेव वस्तु इति यदि चिन्तयामः, अ, यथा सर्वाणि पत्राणि मिलित्वा एकं पुस्तकम् इति वस्तु भवति। सारे पेपर को जोड़कर एक पुस्तक नाम का एक ही वस्तु हो जाता है। तत्र पत्राणि सन्ति, 100 पत्र हैं, किन्तु एकं पुस्तकम् अस्ति, एक ही पुस्तक है। तथैव तत्र सूक्ष्मशरीराणि अनन्तानि भवन्ति, अनंत सूक्ष्म शरीर हो सकते हैं। तर्हि तेषां समष्टिः, उनको मिलाकर हिरण्यगर्भः इत्येवं वेदान्तशास्त्रेऽपि प्रयोगः एवम् अस्ति। तत्र ईश्वरः प्राज्ञः इति किमपि आगच्छति, एकवारं वदामि। प्राज्ञ तथैव स्थूलशरीरस्य व्यष्टि, मतलब एक-एक को सेपरेटली लेकर स्थूल शरीर को हम लेते हैं तो, तर्हि एकवारं वदामि। प्राज्ञ एतत् नाम एकवारं ए सम्यक् रूपेण यदि एतस्य अध्ययनम् अनुभवपूर्वकं भवति, तर्हि कदापि एवं विस्मरणं न भवति। अनुभवपूर्वकम् इत्युक्ते संस्कृतशब्दः एव तादृशः एव शब्दः किमर्थं प्रयुक्तः, वही शब्द क्यों प्रयोग किया है, ये भी अनुभव होना चाहिए। एतदपि अनुभवः भवेत्। एकं क्षणं वदामि। प्राज्ञः तत्र व्यष्टि समष्टि इति उच्यते वेदान्तसारे।
अत्र वेदान्ते व्यष्टि समष्टि वेदान्त इति लिखामि। हम्म, अस्तु समष्टि व्यष्टि स्थूलशरीरस्य समष्टि इति यदस्ति, स्थूल शरीर का जो समष्टि रूप है उसको विश्व कहा जाता है, विश्वः इति उच्यते। हम्म, सूक्ष्म स्थूल शरीरस्य व्यष्टि, तत्र व्यष्टि समष्टि इत्युक्ते यथा पत्रम् इति व्यष्टि, पत्र को व्यष्टि कहा जाता है। व्यष्टि इत्युक्ते सेपरेट्ली, सिंगल सिंगल इति पश्यामः चेत् व्यष्टि, समग्ररूपेण सर्वं मिलित्वा पश्यामः चेत् समष्टि इति। हम्म, समष्टि इति उच्यते। यथा विश्व शब्दः पूर्वं वयं दृष्टवन्तः, विश्व शब्द को हमने पहले देख चुके। यथा विश्वं विष्णुर्वषट्कारो इति। विश्वम् इत्युक्ते सर्वेषां स्थूलशरीराणां समष्टिः अस्ति। समष्टिः इत्युक्ते यथा मम स्थूलशरीरमस्ति, मेरा स्थूल शरीर है, मम स्थूलशरीरं प्रज्वलः इति अहं तत्र नाम एतस्य कृते दत्तमस्ति। एवं भवतां स्थूलशरीरम्, अन्यस्य स्थूलशरीरम्, एवं शतकोटिसहस्रजनानां मनुष्याणां स्थूलशरीरं, प्राणिनां स्थूलशरीरम् इति विभिन्नं विभिन्नम् अस्ति, अलग अलग है। एतेषां सर्वेषां स्थूलशरीराणाम् एकत्वं यदि उच्यते, सबको मिलाकर एकत्व कहा जाता है, तो एकं पुस्तकम् इति यदि उच्यते तर्हि तदेव विश्वम् इति उच्यते। अवगच्छन्ति वा, अवगतं वा? न, किमिति सुलभतया, सुलभमस्ति वा कष्टमस्ति वा एतत्? अस्तु तर्हि तदेव सूक्ष्मशरीरम् इति यदि स्वीकुर्मः, सूक्ष्मशरीरम् इति, यथा अन्नमयकोशः इति यदस्ति तस्य समग्रं विश्वं समष्टि अस्ति। पुनः सूक्ष्मशरीरस्य प्राणमयकोश, मनोमयकोश, यत्र प्राणाः सन्ति, पञ्चप्राणाः, पुनः मनः, पञ्चकर्मेन्द्रियाणि, ज्ञानेन्द्रियाणि, पुनः बुद्धिः, मनः, अहङ्कारः, एतत् सर्वं मिलित्वा यत् सूक्ष्मं शरीरमस्ति, यत् न दृश्यते। यथा बुद्धेः स्कैनिंग कुर्वन्तु इति वैज्ञानिकेभ्यः वदामः चेत् ते स्कैन कर्तुं न शक्नुवन्ति। बुद्धि का स्कैन करके दिखाओ, ते कर्तुं नैव शक्नुवन्ति। मनसः स्कैन कुर्वन्तु, न शक्नुवन्ति। हम्म? पञ्च ज्ञानेन्द्रियाणां कर्मेन्द्रियाणां च स्कैनिंग कुर्वन्तु, न शक्नुवन्ति। किमर्थं? तत्र स्थूलरूपेण ज्ञानेन्द्रिय स्थानं स्कैन कुर्वन्ति। ज्ञानेन्द्रिय का जो स्थान है, उम, ज्ञानेन्द्रियस्य यत् उपकरणमस्ति, ज्ञानेन्द्रिय का जो उपकरण है, स्थूल शरीरमस्ति, ज्ञानेन्द्रियों का जो स्थूल विषय है, उसको स्कैन कर सकते हैं, नेत्रस्य स्कैनिंग कुर्वन्ति। किन्तु तस्य चक्षुरिन्द्रियस्य स्कैनिंग इति न भवति। यथा तत्र एकं स्पेस अस्ति, तत्र किमपि न्यूरान्स् सन्ति, न्यूरान्स् द्वारा एवं किमपि कैप्चर यत् यत् भवति, वर्णज्ञानं यद् भवति तत् बुद्धौ गच्छति सूक्ष्मरूपेण। तत्तु बुद्ध्यां ब्रेन् मध्ये किमपि कार्यं भवति इत्येवं वदन्ति। एतत्तु स्थूलमेव सामान्यतया वदन्ति, स्थूलविषयैः बोलते हैं आधुनिकवैज्ञानिकाः। सूक्ष्मस्य किमपि स्कैनिङ्ग् इति न उच्यते। तर्हि तादृशं सूक्ष्मशरीरं कथम एतत् सूक्ष्मशरीरम् अस्ति इति ज्ञायते? सूक्ष्मशरीर है ऐसा क्यों, कैसे जानकारी मिलता है इत्युक्ते किमपि कारणम् अस्ति खलु। चक्षुरिन्द्रियं पश्यति, केवलं चक्षुरिन्द्रियम् अस्ति चेत् किमपि तस्य पृष्ठे अ, अ, उपकरणं नष्टमस्ति चेत्, उपकरण ठीक नहीं है तो देखने का कार्य भी ठीक नहीं होता है। किंतु तथापि तत्र किमपि अस्ति इन्द्रियम् इति, उस चक्षु को कंट्रोल करने वाला। तद्विषये चिन्तनं कुर्मः इतोपि सम्यक् रूपेण अग्रे। तर्हि तादृशसूक्ष्मशरीराणाम् एकत्वं व्यष्टिः इति उच्यते चेत् तस्य किमपि अस्ति। व्यष्टि समष्टि अत्र
अत्र तत्र न लब्धं किमपि अस्ति जीव विशिव जीवः इति विश्व हिरण्यगर्भः तैजसः इति तैजसः इति स्मरणे आगतं जो तैजसः इति एकः तेजोमयः इति यथा सूक्ष्मशरीरम् एकः तेजः अस्ति तेजस् तस्यापि अस्ति तेन वयं किमपि सर्वं वशं ग्रहणं कुर्मः प्रकाश का ग्रहण बाहर से ग्रहण करते हैं तर्हि समग्रं सूक्ष्म शरीरं सारे सूक्ष्म मिलकर एक कहा जाता है तो मिलित्वा एकम् इति पुस्तकम् इति यदि उच्यते सर्वेषां पत्राणां तथैव सर्वेषां सूक्ष्मशरीराणां समष्टिः तैजसः इत्येवं तत्र हिरण्यगर्भः इति उच्यते। हम्म, एवं तत्र अस्ति। एवमेव पश्यन्ति बहवः विषयाः सन्ति। अस्तु, अधुना हिरण्यगर्भः भूगर्भः इति विषये तत्र किमुच्यते भू भूगर्भः इत्युक्ते भूगर्भे यस्य जिसके गर्भ में पृथ्वी है वो भूगर्भः इति। यथा उदाहरणार्थं ब्रह्माण्डम् इति पश्यामः चेत् ब्रह्माण्डम् इति तत्र अन्त्यमेव नास्ति ब्रह्माण्ड का तो अन्त्य ही नहीं है अनंत ब्रह्माण्डाः सन्ति इत्यपि वदन्ति अनंत ब्रह्माण्ड है एवमेव गच्छामः चेत् कदापि अन्तं न भवति इति तर्हि तादृश ब्रह्माण्डे तत्र गर्भे पृथ्वी अस्ति इति सर्वत्र अस्ति पृथ्वी उसके गर्भे उसी में ही है तस्य अन्तः एव अस्ति इति तर्हि पृथ्वी इति एकं तत्त्वं भूतत्वम् इति भवति इति भूः जो होता है वही भूः तर्हि यद्यद् भवति जो भी हो रहा है यत्किमपि अस्ति भूः इति चिन्तयामः चेत् सर्वं तस्यैव गर्भे अस्ति भूगर्भः तादृशः अस्ति महान् इति माधवः इति शब्दस्य अर्थः एवं दृष्टमासीत् माधवः इत्युक्ते मायाः श्रियाः धवः पतिः माया का जो धव है पति है वो माधवः श्रियः पतिः श्रियः पतिः जो मा इत्युक्ते माता इत्यपि अस्ति इत्युक्ते लक्ष्मीः अस्माकं शरीरम् इति यदि किमपि धनम् इति चिन्तयामः चेत् एतद् धनं कुतः आगतं ये धन कहाँ से आया है जो समग्रं धनं यदस्ति लक्ष्मीः इति अस्ति तेन आगतं शरीरमिति धनं बुद्धिः विद्याधनं सर्वमपि तेनैव तया एव आगतं लक्ष्मीः तस्याः पतिः इत्युक्ते ईश्वरः पालकः इति यः अस्ति जो भी है वो ये है अथवा क्षेत्रस्य पतिः क्षेत्रज्ञः इति क्षेत्र का जो पति है क्षेत्रज्ञ है ऐसा अर्थ होता है माधवः पुनः मधुसूदनः मधुसूदनः इत्युक्ते मधु नाम राक्षसस्य नाशं कृतवान् इति मधुसूदनः इत्येवं गतचर्चायां सम्यक् रूपेण न चर्चितं मनस्थितिः चर्चां कर्तुं सम्यक् नासीत् चर्चा अच्छे तरीके से करने के लिए उतना ठीक नहीं था यथाशक्ति उक्तमासीत् गतदिने अद्य ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अत्र ईश्वरः इति नाम पूर्वम् आगतं वा ईश्वर इति नाम कुत्रापि आगतं वा द्वितीयवारम् आगच्छति वा एतत् नास्ति प्रथमवारमेव आगच्छति प्रभुरीश्वरः इति अस्ति खलु अत्र 17 श्लोक तत्र सर्वशिवस्थाणुर्भूताधिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः इति तत्र ईश्वरः इति नाम पुनरुक्तमस्ति पहले कहा गया है अभी द्वितीय वारम उच्यमानम् अस्ति दोबारा कहने जा रहा है अत्र नाम्नः संख्या 74
74th नेम। सर्वशक्तिमया सर्वशक्तिमत्तया, सबसे शक्तिमान होने के कारण ईश्वरः इति अत्र दत्तं। पुनः पूर्वं भाष्ये भिन्नं किमपि दत्तमस्ति वा? पूर्वं ईश्वरशब्दस्य अर्थः किमस्ति अत्र? अ, प्रभवः प्रभुः निरुपाधिकमैश्वर्यमस्ति अस्य अस्य इति ईश्वरः। निरुपाधिकम् ऐश्वर्यम् इत्युक्ते एतस्य ऐश्वर्यम् एतावदेव, इतना ही है, ऐसा नहीं है, इसलिए ईश्वरः। अ, उपाधि रहित, यथा प्रधानमन्त्री इत्यस्य केवलं कालेन सम्बद्धः भवति, केवलं 5 वर्षम् इति भवति। तादृशम् ऐश्वर्यं नास्ति, सः निरन्तरम् ईश्वरः इति तत्र आगतम् आसीत्। सर्वेश्वरः इत्यपि उच्यते, सर्वेश्वरः इत्यपि वदन्ति। अत्र सर्वशक्तिमत्तया ईश्वरः। विक्रमी इति नाम विक्रमः शौर्यं, विक्रमः शौर्यं, तद्योगात् विक्रमी, शौर्यं एतेन युक्तमस्ति, शौर्य इसके साथ है, युक्त है, तर्हि विक्रमी, विक्रमी इति एतस्य विषये भाष्ये बहु अल्पमेव दत्तमस्ति। अ, यथा तेषां जीवनकाले यावत् कर्तुं शक्तवन्तः ते सर्वं कृतवन्तः, बहु अल्पमस्ति, अल्पमेव जानन्ति इति न चिन्तनीयं। भाष्यम् अल्पमस्ति चेत् एतस्य भाष्यं कर्तुं तावान् समयः आसीत्, अन्येषु ग्रन्थेषु एतेषां मतं ज्ञातुं शक्यते इत्यर्थः। इनका मत को जानने के लिए दूसरे ग्रंथ को भी पढ़ सकते हैं ऐसा। तर्हि तत्र विक्रम इति शब्दस्य अर्थं पश्यामः कोशे। अस्तु, अधुना विक्रमः इति पुल्लिङ्गे शब्दः अस्ति, विशेषेण क्रामति इति विक्रमः, विशेष रूप से क्रमण करता है। क्रामयति इत्युक्ते चलति इति, क्रमणं, क्रमणम् इत्युक्ते चलनम् इति, विशेष रूप से चलने वाला इत्युक्ते विक्रमः इति। विष्णुः इत्यर्थः अस्ति विक्रमः। यथा विष्णुसहस्रनामस्तोत्रे ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः, विक्रमः क्रमः इति अस्ति। शौर्यातिशयः, शौर्य बहुत कुछ है, एवं अर्थः अस्ति। अतिशक्तिता, अतिशक्तिता इत्यमर भरतौ। अन्योन्यदर्शनप्राप्तविक्रमावसरं चिरात् राम रावणयोर्युद्धं चरिता चरितार्थमिवाभवत्। अनयोन्य विक्रमावसरं चिरात्, विक्रमावसरं, विक्रम अवसर था वो राम रावणयोर्युद्धम इति। क्रांतिमात्रं, पुनः विक्षेपः रामायणे। आजानुबाहुः सुशिराः सुललाटाः सुललाटसु सुविक्रमः इति रामायणे तत्र रामस्य वर्णनम् आगच्छति खलु, राम का जो वर्णन आता है। आजानुबाहुः, सुशिराः, आजानुबाहुः है, सुशिराः, तस्य शिरः सम्यक् अस्ति, एकत्र वक्रं वक्रं नास्ति, तस्य शिरः समानमस्ति, सुन्दर आकारेण शिरः अस्ति। आजानुबाहुः सुशिराः सुललाटः, उत्तमललाटः अस्ति। ललाटः इत्युक्ते जो आगे फोर हेड इति वदन्ति वा, किं वदन्ति ललाट इति? हणे इति कन्नड भाषायां। आम्, सुल फोरहेड् एव। फोर हेड इति वदन्ति, सुललाटः। सुविक्रमः इति एवं रामस्य वर्णने, विक्रमः अपि सम्यक्, तस्य क्रमणं, यथा युद्धे तस्य क्रमः कथं भवति, विक्रमः विशेषक्रमः भवति, युद्ध में भी विशेषक्रम होता है। सर्वेषु कष्टतम कार्येषु कथं भवति, विशेषक्रमणं भवति, अच्छा क्रमण होता है। पुनः चिन्तने विक्रमः, सामर्थ्ये विक्रमः, विशेषं भवति तस्य इति। विशेषं भवति इत्युक्ते
किमपि सम्यक् भवति इत्यपि अर्थः। अ, तत्र विक्रमादित्यराजा, ओ विक्रमादित्यः इत्येवं राजा अपि एकः उच्यते। यथा धन्वन्तरिक्षपण कामर सिंह वेताल भट्ट घटकर्प घटकर्पर ख्यातो वराहमिहिरो नृपते सभायां रत्नानि वै वररुचिर् नवविक्रमस्य रत्नानि। विक्रम के 9 रत्न हैं, विक्रमस्य नवरत्नानि सन्ति, विक्रम के 9 रत्न हैं। कानि तानि? धन्वन्तरि क्षपण कामर धन्वन्तरि क्षपण कामर सिंह शंकु वेतालः वेताल भट्ट घटकर्पर कालिदासाः ख्यातो वराहमिहिरो नृपतेः सभायाम्। इत्युक्ते एते सर्वे विक्रमेषु ख्याताः सन्ति इत्येवं किमपि अस्ति। एतत् सम्यक्तया ज्ञात्वा अवलोकनीयम् इति नवरत्नश्लोकः। चरणः शक्तिः इति राजनिर्घण्टः स्थितिः। भागवते संप्लवः सर्वभूतानां विक्रमः प्रतिसङ्क्रमः इष्टापूर्तस्य काम्यानां त्रिवर्गस्य च यो विधिः। इष्टापूर्तस्य काम्यानां त्रिवर्गस्य च यो विधिः विक्रमस्थितिः प्रतिसङ्क्रमो महाप्रलयः। ओ विक्रमः इत्युक्ते स्थितिः इति अस्ति। स्थितिः इत्युक्ते अधुना अच्छे रूप से दुनिया चलने को विक्रम कहते हैं। विशेषेण क्रमति इति, चलति इति दुनिया जगत। संक्रमः इत्युक्ते संगच्छति, स्वस्थितिं संगच्छति, खुद के स्थिति को लय हो जाता है, तर्हि संक्रमः इति महाप्रलयः इति तट्टीकायां श्रीधरस्वामी वदति एवं। प्रभवादि षष्ठी संवत्सरांतर्गत चतुर्दशं वर्षम् ईश्वरो विक्रमी धन्वी। तत्र विक्रमः इत्येकः सर्व, विक्रम नाम संवत्सरः इत्येवम् अस्ति, संवत्सर का नाम। अधुना क्रोधी नाम संवत्सरः, इस संवत्सर का नाम क्या है? क्रोधी। तर्हि विक्रम नाम संवत्सरः इत्येवमपि अस्ति। यथा जयन्तो सर्वशस्यानि मेदिनी निरुपद्रवा लवणं मधुगन्तव्यं च महार्घ्यं विक्रमो प्रिये इति ज्योतिषशास्त्रे। पुनः स्वनामख्यातक अस्तु। एवं विविधा अर्थाः अत्र विक्रमशब्दस्य अस्ति। त्रिविक्रमः इत्यपि श्रूयते। त्रिविक्रमः इत्युक्ते कौन है त्रिविक्रमः? त्रिविक्रमः इत्युक्ते तत्र कस्य? विष्णोः कृते एव उच्यते। इत्युक्ते त्रयाणां लोकानां कृते विक्रमः अथवा त्रिषु कालेषु विक्रमः इति वा, अहं न जानामि। त्रिविक्रम इत्यस्य वास्तविक अर्थः कः इति। तत्र त्रिलोकानां विक्रमः इति वदामः चेत् क्लेशः नास्ति। त्रिलोकेषु विक्रमः, त्रिकालेषु विक्रमः, अथवा त्रिमूर्तिसदृशः त्रिविक्रमः इति, त्रिमूर्तिस्वरूपः इत्यपि वक्तुं शक्यते। अन्यत् किं किम् अस्ति इति अवलोकनीयम्। विशेषेण क्रासति, पुनः विक्रमादित्य नृपे, पुनः क्रमणे जाने में विक्रम कहते हैं। चरणे एकैकं पादं स्थापयामः चेत् वो त्रिविक्रमः इत्युक्ते वामनः। त्रयाणां लोकानां तत्र तत्र अधिपतिः इति। एकं चरणं पृथिव्याम्, एकं चरणं तदेव लोके अस्ति। शौर्यातिशये, शौरिके
अतिशय में। पुनः एवं वत्सरः, कोई एक संवत्सर है उसमें। एवं त्रिविक्रमः इति विक्रमी, तादृश विक्रमणम अस्मिन् वर्तते, ऐसे विक्रम इसमें है इसीलिए वो विक्रमी। अथवा चलाने वाला, क्रामयति, दुनिया को चलाने वाला, क्रामयति इति विक्रमी। अथवा तत्र एकः श्लोकः कन्नडभाषायाम् अहं मङ्कुतिम्मनकग्गा इति वदामि खलु, तत्र एकः पङ्क्तिः अस्ति, अ, सृष्टिकथे, हुट्टुकथे, कट्टुकथे, विलयकथे, बरीयकथे। हुट्टुकथे इत्युक्ते तत्र जन्मस्य कथा केवलं कथा अस्ति, तत्र सत्यं नास्ति। जन्म, एतस्य जन्म भवति, मरणं। विलयकथे, बरीयकथे, प्रलयकथा केवलं कथा अस्ति, तत्र केवलं कथा। हमें समझने के लिए ऐसा प्रलय सृष्टि एवं उच्यते केवलम। ಹುಟ್ಟು ಸಾವುಗಳಂತೂ ಪುರುಳಿನೆರಡು ದಶೆ, जन्म मरणम् इति मिथ्यायाः दशाद्वयमस्ति। जन्म होता है, मरण होता है, ऐसा कहना भी पूरा ऐसा। एवं तत्र किमपि सत्यम् अस्ति इति साररूपेण सत्यम् इति न स्वीकर्तव्यम्। अंतिम सत्य है ऐसा, वही जन्म मरण ही सत्य है, ऐसा नहीं चिंतन करना है। नित्य परिवर्तनय चैतन्य नर्तनये, नित्यं यत् परिवर्तनं जायमानं चैतन्यस्य नर्तनं यदस्ति, जो चैतन्य का नर्तन है, नाट्य है, सत्य जगदलि काणो मंकुतिम, यही सत्य है दुनिया में, देखो इस सत्य को। एवं तत्र अस्ति, इत्युक्ते किं सत्यमस्ति जगति, नित्यपरिवर्त्यमान चैतन्यनर्तनमेव सत्यमस्ति इति। तर्हि विक्रमः इत्युक्ते सम्यक् रूपेण क्रमणमस्ति, नर्तनमस्ति अत्र। नट नाट्यमस्ति, तादृशं नाट्यं, चैतन्यस्य नाट्यमस्ति, चैतन्य का नाट्य है, एनर्जी इत्यस्य नाट्यं, तदेव सत्यम् अस्ति। तर्हि एतत् जन्म प्राप्तम्, एतत् मरणं प्राप्तम् इति भवतु, किन्तु तत्तु निरन्तरं परिवर्त्यमानमेव भवति इति। एकमेकं क्षणमपि परिवर्त्यमानं भवति, एक एक सेकेंड में भी बहुत सारे परिवर्तन हो जाते। तर्हि एवमस्ति। पुनः विक्रमी धन्वी, तत्र मेधा, धन्वी इति शब्दस्य समयः तु 8:08 इतोपि 5 निमिषं करोमि। धन्वी इत्युक्ते धनुः अस्य अस्ति इति धन्वी, धनुः अस्य अस्ति इति धन्वी। व्रीह्यादि, व्रीह्यादित्वादि, आदि, आदि प्रत्ययः, व्रीह्यादित्वात् इनि प्रत्ययः इति किमपि अस्ति। रामः शस्त्रभृतामहम् इति भगवद्गीतायाम् आगतं खलु। रामः शस्त्रभृतामहं, शस्त्र ग्रहण करने वालों में मैं राम हूँ, एवम् आगतम् इति भगवद्वचनात्। सः धन्वी, धन्वी धनु को ग्रहण करने वाला। तर्हि धनुः इति शब्दस्य अर्थं पश्यामः एकवारं। धनुः इति शब्दः कथम् आगतम्? धनुस्, धनुस् इति शब्दः कारान्तः, किं कः लिङ्गः, अधुना वदामि। सकारान्तः पुल्लिङ्गः, पुनः नपुंसकलिङ्गः अपि अस्ति धनुशब्दः। नपुंसकलिंग में भी है धनु शब्द, पुल्लिंग में भी है। तथा धन, धन, अर्थर्प व पीति इति किमपि अस्ति। पीयालवृक्षः, पीयालवृक्षः इति मेदिनी। पुनः धनति, धनतीति धनुः, धनति, धन धन इति शब्दं करोति इति वा, धनति इति धनुः, धन शब्दे, हाँ तदेव धन, धन अर्थः शब्द, शब्दार्थे अस्ति। धन धन इति शब्दं करोति खलु, यदा वयं त्यजामः तर्हि धन इति शब्दं करोति। धनति इति धनुः,
धन शब्दे प्लस अर्ति प्रवपीति इनि उसिहि स इति च निति व्याकरणांशः। शर निक्षेप यंत्रम, शर को क्षेपण करने वाला यंत्र को धनु कहता है। धनुक इति भाषा, धनुक इति भाषा तात्पर्यः चापः धन्व शरस शरसनम शरसनम क्रोध क्रोदंड क्रोदंडम क्रोदंडम कार्मुकम ईश्वासः इत्यमरः। ऐसे अलग अलग नाम है धनु का। स्थावरम गुणी शरवापः तृण तृणता त्रिणता इति शब्दकोशः। अस्त्रं धनुः इति जटाधरः। तारकं काण्डं। पुनः धनुस्तु द्विविधं प्रोक्तं शार्ङ्गं वांशं, शार्ङ्गं वांशं तथैव च। दो प्रकार के धनु कहा जा होता है। शार्ङ्गं वांशं, शार्ङ्गम् इत्युक्ते कश्चन वृक्षस्य अस्ति वा अहं न जानामि। वांशम् इत्युक्ते बिदिरु इति कन्नडभाषायां, तत्र हिन्दीभाषायां आङ्ग्लभाषायां बेम्बू इति, हिन्दीभाषायां बांस इति प्रायशः बांस। तर्हि वांशं धनुः पुनः शार्ङ्गं धनुः इति। शार्ङ्ग इत्युक्ते मया न अधुना न जानामि। कोमलं वृढता, कोमलं वर्णवृढता तयोर्गुण उदाहृतः। सुखसम्पत्तिकरणं सम सममुष्ट्यायतं धनुः। विपदो मुष्टि वैषम्ये तदंगे भंगमावहेत्। विपदो मुष्टि वैषम्ये तदंगे भंगमावहेत् इति युक्तिकल्पतरुः। धनुर्विद्या धनुर्विद्यारंभ दिनम यथा, धनुर्विद्यारंभ करने के लिए ऐसा दिन कहा जाता है। शनि भौम बुधान्येषु, शनि भौम बुधान्येषु वारेषु सुतिथौ हरौ प्रबुद्धे चापविद्याया आरंभ शुभदो मतः। ऐसे आरंभ करना शुभ होता है। ज्योतिषसार संग्रह विद्यारंभो नक्षत्राणि तत्र शुभानि। असौ एव लोकेषु अस्याः प्रचारमकरोत्। तदुक्तं वैशम्पायनः। असिः पूर्वं मया सृष्टो दुष्टनिग्रहकारणात्। असिः वैशम्पायनः वदति, वैशम्पायनेन एवम् उक्तम्। असिः पूर्वो मया सृष्टः। असिः इत्युक्ते एतत् धनुः पुनः बाणः, एतत् मया सृष्टः दुष्टनिग्रह कारणात्, दुष्टों का निग्रहण करने के लिए। भवादृश समीपस्थो लोकान् शिक्षन् चरत्यसौ। भवादृशो समीपस्थो अ, अ, आपके जैसों के समीप रहकर लोकान शिक्षण चरत्यसौ, लोगों को शिक्षण करते करते ये चलता है। धनुराद्यायुध धनुराद्यायुध व्यक्तौ, आयुध व्यक्तौ त्वमेवादिः स्मृतो मया, त्वमेव आदिः स्मृतो मया। पीतः स्वर्णवर्णो वा पर्वतचरः महाशब्दकरः पूर्वदिक् स्वामी दृढांगः रूक्षः क्षत्रियवर्णः ऊष्मः इत्येवम् अग्निराशिः एतद्राशिजात फलं यथा क्रोधी इत्युक्ते एवमेवं तत्र धनुष शब्दस्य तु एतावत् वयम् अबो इति आङ्ग्लभाषायाम् आर्म्ड वित् अबो इत्येवं। तर्हि धन इति शब्दं करोति, धन शब्द करता है, इसलिए धनु। तर्हि धन्वी, ऐसा धन शब्द करने वाला धन्वी इति। तत्र कथमस्ति
धन् शब्दं करोति इति धनुः। एषः रामः धन्वी इति अस्ति, राम को धन्वी। राम शस्त्र भृतामहं, शस्त्र को पकड़ने वालों में मैं राम हूँ। तर्हि रामः हिंसां करोति वा? अधुना आधुनिककाले गान्धीजी तु अहिंसया एव एतत् कृतवान्। गान्धीजी सामान्यमानवः एव अहिंसया तत्र एतत् प्राप्त्वा किञ्चित् युद्धादिकम् अवाय्ड् कृतवान्। तर्हि रामः किमर्थम् अहिंसां न करोति? सः तु देवः अस्ति, तस्य सामर्थ्यम् इतोपि अधिकं भवति। तर्हि सः किमर्थं कर्तुं न शक्नोति इत्युक्ते, यथा तत्र एक तु कथा उच्यते, राक्षसो भूत्वा 10 वर्षाणि तिष्ठति, तत्र राक्षसो भूत्वा वर्षद्वयं लघु अल्पायुष्यं भवति, सज्जनो भूत्वा दीर्घायुष्यं भवति, किन्तु विष्णोः दूरं गच्छति इत्येवं उक्तमस्ति खलु। तत्र राक्षसाः अपि के सन्ति? वैकुंठ में विद्यमानाः एव सन्ति खलु। वैकुंठ में जो लोग थे वही लोग ऐसे ही कोई लीला में पृथ्वी में प्रवेश करते हैं एवं तत्र विष्णोः पार्षदौ इति उच्यते। सेवकौ द्वारपालौ एव आगच्छतौ इत्येकं। पुनः राक्षसः इत्येतत् तेषां किम् अस्ति? ते कथञ्चित् मरणमेव प्राप्नुवन्ति खलु। कालोऽस्मि लोकक्षयकृत् प्रवृद्धः, कालः अस्ति। सः कालः एतद्रूपेण आगतः, धनुरूपेण कालः आगतः। अत्र हिंसा कथम् इति? धनुरूप से काल ही आया है। कालः किमपि प्रलयरूपेण आगच्छति, अथवा किमपि भूकम्पनरूपेण आगच्छेत्, अथवा वार्धक्यरूपेण कालः आगच्छति। वार्धक्यम् इत्युक्ते वृद्ध, बूढ़ा होकर वो भी वैसा भी काल आता है। केनापि रूपेण कालः आगत्य मरणं करोति एव। कालः तु साक्षात् भगवान् एव, सः हिंसकः इति उच्यते वा? सर्वेषां नाशं करोति सः हिंसकः इति नास्ति, सः लयकारकः अस्ति। तर्हि धनुरूपेण कालः अस्ति एषः रामः। तर्हि धनुं स्वीकृत्य तस्य नाशं करोति। तत्र का समस्या अस्ति? स्वयमेव राक्षसः तत् जीवनं न इच्छति, वैसे जीवन को इच्छा नहीं करता है, तादृशं जीवनं स्वयमपि न इच्छति, स्वयमपि युद्धं कर्तुम् इच्छति, स्वयं वो राक्षस युद्ध करना चाहता है, स्वयं नष्टः भवितुम् इच्छति, अथवा स्वसामर्थ्यं द्रष्टुम् इच्छति। अहं नष्टः न भवामि, भवामि वा पश्यामि, मैं नष्ट होता हूँ या नहीं मैं देखता हूँ, मम पराक्रमं पश्यामि। हुँ? अथवा लघु किमपि विजयं प्राप्नोति चेत् तस्य पश्यतु अहं न नष्टः, अहम् इतोपि प्रयासं करोमि, मैं और देखना चाहता हूँ। सः न जानाति, सः नष्टः भवितुं भवति इति टेस्ट् कर्तुं, अहं नष्टः भवामि वा? मैं नष्ट हो जाता हूँ क्या? यथा विजयं प्राप्नोति चेत् तस्य अ, आनन्दः वर्धते, उसका आनंद बढ़ता है। पश्यतु अहं न नष्टः इति। तर्हि तृप्तः भवेत् तेन। एक बार तृप्त हो जाना चाहिए, उसको आनंद बढ़ गया, मैं नष्ट ही नहीं होता हूँ ऐसा उसको कन्फर्म हो गया, तो पुनः युद्धं किमर्थं करोति? तर्हि तस्य इच्छा अस्ति पुनः नष्टः भवामि वा न वा पश्यामि इति, देखता हूँ, टेस्टिंग करोति। तर्हि टेस्ट् मध्ये कदापि फेल् भवितव्यम्। आं भोः भवान् नष्टः भवति एतावत् पर्यन्तं, तर्हि हिंसनं न कृतमस्ति खलु तस्य कृते। अब तक यथा राक्षसः एतावत् कार्यं कर्तुं तावत् पर्यन्तं किमपि न कृतवान्, तस्य कृते पोषणं कृतवान् भगवान् स्वयमेव। यथा रावणः इत्येव चिन्तयामः। रावणः दुष्टः, दुष्टबुद्धिः अस्ति, नाशनं कर्तुं शक्यते स्म खलु। शिवः किमर्थं तत्र तपः फलं दत्तवान्, तप का फल क्यों दिया? न देयमासीत्, किन्तु सः निष्कल्मषः इति कस्यापि कृते, यथा वृष्टिः सर्वेषां दुष्टाय शिष्टाय अपि समानरूपं फलं, समानरूपवृष्टिं ददाति,
तत्र दुष्टशिष्टभेदं न पश्यति, तथैव परमेश्वरः अपि दुष्टशिष्टभेदं न पश्यति, तस्य तपः फलं सः दत्तवान्। तर्हि एतत् सर्वं किमस्ति? हिंसा अस्ति वा? पुनः सः तस्य कृते शक्तिम् अपि दत्तवान्, तत् यत्किमपि बुद्धिं दत्तवान्, तस्य पालनं कृतवान्, एतावत्पर्यन्तं नाशं न कृतवान्। तर्हि अस्ति, किन्तु नाशः सर्वेषां भवितव्यमेव। कालः केनापि रूपेण आगच्छति। तर्हि धन्वी भूत्वा श्रीरामः धनुषा एतस्य हननं कृतवान्, संहारं कृतवान्। संहार इत्युक्ते संलयं कृतवान्, अच्छे तरीके से लय कर दिया इत्येवम् अस्ति। तर्हि धन्वी इत्युक्ते ओ भगवान् धनुर्धरः अस्ति, मूर्तिमान् अस्ति इति न चिन्तनीयं। पुनः धन्वी इत्युक्ते तत्र एवं वदन्ति, ऐसे भी बोलते हैं, असत कल्पना से असत का ही प्राप्ति होता है, असत कल्पनया असदेव प्राप्यते इत्यपि उच्यते। तर्हि रामः धनुर्धरः एतत् सर्वम् असत् अस्ति, ये सब कुछ असत है। इसको कल्पना, इसको स्मरण करने करने से तुम्हारे मन में असत का ही स्फुरण होने लगता है। एवं तत्र एवमपि कथयन्ति, ऐसे भी कहने वाले लोग हैं। किन्तु तत्र यदा कमलनेत्रम् इति वदामः, कमलनेत्र कहा जाता है, तर्हि वयं किमपि कमलं नेत्रे कमलं पश्यामः वा? नेत्र में कमल देखते हैं क्या? नास्ति। कमलदर्शने यः आनन्दः भवति, तम् आनन्दं वयं पश्यामः, उस आनंद को हम देखते हैं। तथैव कश्चन रामस्य रूपम् इति पश्यामः, कृष्णस्य मूर्तिं पश्यामः, अथवा कृष्णनामस्मरणं, रामनामस्मरणं, रामनामध्यानं कुर्मः, तर्हि वयं किं स्थूलमेव चिन्तयामः वा? स्थूल ही चिन्तन करते हैं क्या? ज्ञानं किं भवति? ज्ञानं तु सूक्ष्ममेव अस्ति, ज्ञान तो सूक्ष्म ही है। रामस्य ज्ञानं सूक्ष्मं, कृष्णस्य ज्ञानं सूक्ष्मं। तत्रापि धनुर्धरः इति यदा उच्यते, तर्हि स्थूलपदार्थस्य स्मरणेन तत्र सूक्ष्मः एव आनन्दः भवति खलु, अव्यक्तः आनन्दः भवति। तत्र आनन्दस्य मूर्तिः इति वक्तुं शक्यते वा? आनंद का कोई हम मूर्ति को मन में शिल्पन कर सकते हैं क्या? यथा राममेव स्थूलरूपेण शिरसि शिल्पनं कुर्मः वा वयम् इत्युक्ते, तर्हि वयं तु तत्र आनन्दः तु अमूर्तमेव, तत्र अव्यक्तमेव भवति, अव्यक्त आनंद ही होता रहता है दिमाग में। तर्हि तदेव मूर्ति अस्ति इति असत् कल्पनाम् अन्ये अन्ये जनाः कुर्वन्ति। वो केवल मूर्ति है, वो केवल पत्थर है, अथवा सः केवलं पुस्तके कल्पितः पदार्थः अस्ति इत्येवं तत्र ते एव असत् कल्पना कुर्वन्तः सन्ति इति मनसि एवं भासते। मया उक्तं कियत् सम्यक् अस्ति इति भवन्तः स्वयं तत्र एकवारं पश्यन्तु, कुत्रापि विरोधः भासते इति चेत् वदन्तु। तर्हि धन्वी इति नाम तत्र स्वीकृतम्। एतावत् भवतु। किमपि वक्तव्यमस्ति वा? हम्म, बहु दीर्घ जातं, विलम्बः जातः चर्चा। चिन्ता नास्ति खलु? चिन्ता नास्ति। ध्यानमासीत् वा सम्पूर्णम् अत्रैव, अथवा कार्याणि अपि भवन्ति अस्मिन् समये, कार्य भी रहते हैं? आं तदेव कार्यमध्ये किञ्चित् ध्यानं तत्र गच्छति, किन्तु गच्छति, मध्ये मध्ये अत्र ध्यानं भवति। आम् आम् कियत् सम्पूर्ण प्रतिशतं भवति? कियत् प्रतिशतं? पर्सेण्टेज्? 75% ओ 75%। 70%। रेखा भगिन्या कथं, कियत् प्रतिशतं ध्यानं भवति अत्र? 90% maybe. ओहो, दीक्षा भगिन्याः? No, sorry, not you. 100% ध्यानं ददामि। अस्तु अस्तु अस्तु, यथाशक्ति भवतु। अहमपि यथाशक्ति तत्र मूलसत्यं यदस्ति तत्र ध्यानं दातुं प्रयासं करोमि। यथा अहं यद्वदामि तत्र भवन्तः ध्यानं कुर्वन्ति। अहमपि अत्र पङ्क्तिः यत् भगवद्वचनं यदस्ति
तत्र ध्यानं दातव्यं 100%, प्रयासः क्रियते। भवतु, पुनर्मिलामः। श्रीकृष्णार्पणमस्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीकृष्णार्पणमस्तु। धन्यवादः।